నమో నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 72వ దశకం. కంసోద్ధనారదగిరావ్రజవాసినం త్వాం ఆకర్ణ్యధీర్ణహృదయः సహి గాదినేయం आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तासाज्ञयैव पुनरीक्षितुमुद्यतास्त्वाम् आनन्दभारमतिभूरितरं बभारा सोऽयं रथेन सुकृती भवतो निवासं गच्छन्मनोरथगणांस्त्वयि धार्यमाणान् आस्वादयन्मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं प्रक्ष्यामि किं स्विदपि नाम परिष्वजे किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गं भूयः क्रमादभिविशन् भवदङ्घ्रिपोतं बृन्दावनं हरिविरं च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्षा पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लवविशेषविभक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मिताद्रवदनौ स युवां ददर्श दोराद्रथात् समवरुह्य नमन्तमेनं उत्थाप्य भक्तकुलमौलिमधोपगोहन् वर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहं निनेधा नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितं निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रगृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रिविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని అక్రూరుని ఆగమనము అను 72వ దశకం సమాప్తం. జై గోవింద, జై శ్రీకృష్ణ. ఓం నమో నారాయణ. జై శ్రీరామ్.